से मको बबरा की यदो निदेद सरपर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरिताद्यग्निः तामग्निवन्नां तपसा ज्वलन्तीं वैरोदनीं कर्मबलेषु युष्टाम् दुर्गां देवी त्वं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयालव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः कोश्च वृत्ति बहुना न भवा शोकाय प्रलयाय संयोः विश्वानि नो दुर्गः जातवे दक्षिन्धुन्ननापुरितादिपर्षे अग्ने अस्त्रिवन्मनसा गृणानोऽस्माकं भोज्यविदा तनूनां व्यवनार्यदगुं सनमानमुग्रमग्निगुं हुवेव परमात्पदस्तावे तनः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरिताद्यग्निः तत्कोषिकमीज्यो अध्वरेषु सनाश्रवो दानव्यश्च सत्ति स्वाञ्चाग्ने सर्वं त्रिप्रयस्वास्मभ्यं च लोभगमाय दत्त्वा गोभ्यर्जुष्टमयुजो निषिक्तं तमेन्द्रविष्टारनु सञ्चरेम नागस्य भृष्टमपि सम्पदानो वैष्णवीं लोकैहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्।